वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः अद्य नवाह्निक महाभाष्ये अष्टमाह्निके स्थानिवदादेशो नल्विधौ इति सूत्रस्थः स्थान्यलाश्रये विधौ कर्तव्ये अनल्विधौ इति निषेधः अथवा अविशेषेण इत्यंशः प्रस्तूयते। तथा शब्दनित्यत्वे स्थान्यादेशभावः कथं संगच्छते इत्यंशोऽपि अत्र पाठ्यांशे प्रस्तूयते। अस्य पाठ्यांशस्य मुख्याः अंशाः भवन्ति स्थानिवदादेशो नल्विधौ इत्यत्र अनल्विधौ इति निषेधः वर्तते। तत्र संशयः भवति स्थान्याश्रये विधौ प्रतिषेधः अथवा अविशेषेण नाम स्थान्यलाश्रये विधौ प्रतिषेधः एवमेव आदेशाश्रये आदेश अलाश्रये विधौ अपि प्रतिषेधः इति पक्षद्वयम् अत्र वर्तते। द्वितीयः अंशः पक्षद्वये नाम स्थान्यलाश्रये विधौ प्रतिषेधः इति पक्षः अथवा अविशेषेण विधौ प्रतिषेधः इति पक्षः अनयोः पक्षयोः कः पक्षः ज्यायान् इति अंशः विचार्यते। तृतीयः अंशः एकदेशविकृतस्य उपसंख्यानम् इति। यत्र एकदेशस्य विकारः भवति तत्रापि स्थानिवद्भावः वक्तव्यः इति। तदुत्तरं किमुक्तम्? अनन्यत्वात् इत्युक्तम्। अर्थात् एकदेशविकृतस्य स्थानिवद्भावकथन आवश्यकता नास्ति। एकदेशविकृतमनन्यवत् इति परिभाषयैव स्थानिवद्भावः अर्थात् स्थानिवद्भावेन यादृशम् अपेक्ष्यते तादृशम् एकदेशविकृतन्यायेनैव सिद्ध्यति इति। चतुर्थः अंशः शब्दानित्यत्वप्रसङ्गः। यदि एकदेशस्य विकारः एकदेशविकृतमनन्यवत् इत्युच्यते तर्हि शब्दानाम् अनित्यत्वप्रसङ्गः। शब्दनित्यतावादिनः वैयाकरणाः इदानीं स्थानी आदेशः इत्युक्तौ उत्पत्तिः निवृत्तिः तदानीं शब्दानाम् अनित्यत्वं प्रसज्येत इति शङ्कायां सिद्धान्तिना समाधानमुक्तम्। ततः पञ्चमः अंशः शब्दनित्यत्ववादिनः वैयाकरणाः अस्मिन् पक्षे स्थानी आदेशः इति प्रयोगः कथम् उपपद्यते? स्थानी आदेशः विद्यमानस्य निवृत्तिः आदेशः अयं व्यवहारः कथं संगच्छते इति प्रश्नः भवति। ततः षष्ठः अंशः भवति बुद्धिविपरिणामेण स्थान्यादेशभावः इत्युक्तं। तदानीम् अपवादे उत्सर्गकृतं प्राप्नोति इति शङ्का कृता। शङ्कायाः समाधानमपि उक्तम्। एवम् एते अस्य पाठ्यांशस्य मुख्याः अंशाः। उपोद्घातः स्थानिवदादेशो नल्विधौ इति किल उक्तम्।
आदेशः स्थानिवत् स्यात् भवतु। ततः किं वर्तते अनल्विधौ इति। अलाश्रये विधौ स्थानिवद्भावः न भवति इति। तत्र संशयः भवति, केवलम् अल् इति वर्तते, अला स्थाने सम्बध्यते वा अथवा स्थाने सम्बध्यते आदेशोऽपि सम्बध्यते इति शंका क्रियते। अर्थात् आदेशिनि अलाश्रये प्रतिषेधो वा अविशेषेण प्रतिषेधो वा इति पक्षद्वयम्। पक्षद्वये यदि प्रथमः पक्षः स्वीक्रियते तर्हि नाम स्थान्यलाश्रये विधौ कर्तव्ये प्रतिषेधः इति यदि प्रथमः पक्षः, तदानीं कुरु वध पिबां गुणवृद्धि प्रतिषेधः इति शंका कृता। कुरु पिब वध, कुरु पिब तत्र लघुपदगुणः प्राप्नोति, वध इत्यत्र अत उपधायाः उपधावृद्धिः प्राप्नोति, तेषां प्रतिषेधः वक्तव्यः इति। आदेशिनि अलाश्रये प्रतिषेधः इति पक्षे तत्र तेषां परिहारः उक्तः। ततः द्वितीयः पक्षः वर्तते अविशेषेण। अविशेषेण नाम आदेशिन्यलाश्रये इति नियमः नास्ति। तदानीं द्वितीयपक्षे रामाय इति एकम् उदाहरणं स्वीकुर्मः। तत्र सुपि च राम य एवं वर्तते। तत्र सुपि च इति दीर्घः कर्तव्यः। दीर्घे कर्तव्ये स्थानिवद्भाव निषेधः। आदेशालं पुरस्कृत्य सुपि च इति दीर्घः प्रवर्तते। अतः तस्मिन् कर्तव्ये स्थानिवद्भाव निषेधेन सुत्वस्य अतिदेशः न भवति। प्रथमपक्षे यथा दोषाः वर्तन्ते तथा द्वितीयपक्षेपि दोषाः सन्ति। एवं अरुदितां तत्र बलादित्वम् अतिदेष्टव्यम्। आदेश अलाश्रयः विधिः भवति, तत्रापि स्थानिवद्भावनिषेधः। इडागमः न स्यात् भुवनम् इत्यादौ प्रत्ययत्व अतिदेशः न भवति अविशेषेण इत्युक्तौ। एवं प्रथमपक्षे दोषः वर्तते, द्वितीयपक्षेपि दोषः वर्तते। तयोः मध्ये कः पक्षः ग्राह्यः इति विचारः तत्र पाठ्यांशे प्रवर्तते। आदेशमात्रस्य ग्रहणम् इति। अनन्तरं किमुक्तम्? आदेशमात्रस्य ग्रहणं नाम स्थानिवत् आदेशः इत्युक्तम् एकदेशविकृतस्य उपसंख्यानं। यत्र एकदेशस्य विकारः भवति तत्र स्थानिवद्भावः न भवेत्। तदर्थम् एकदेशविकृतस्य स्थानिवद्भावः वक्तव्यः इत्युक्तम्। तदनन्तरं किमुक्तम्? एकदेशविकृतमनन्यवत् इति न्यायेनैव सिद्ध्यते। तत्र एकदेशविकृतस्य कथन आवश्यकता नास्ति, स्थानिवद्भाव कथन आवश्यकता नास्ति इत्युक्तम्। तदानीं शब्दानाम् अनित्यत्व प्रसंगः
इति एवं रीत्या विचारः तत्र प्रवृत्तः। ततः किमुक्तम्? आदेशपदं वर्तते, आदेशग्रहणसामर्थ्यात् आदेशमात्रस्य ग्रहणं। यथा श्रौतस्थान्यादेशभावस्य एवं आनुमानिकस्थान्यादेशभावस्यापि ग्रहणम् इति। ततः अंशः अपवादे उत्सर्गकृतं प्राप्नोति इति। अपवादे उत्सर्गकृतं प्राप्नोति। इदानीं किमुक्तं? शब्द नित्यता साधनाय बुद्धिविपरिणामेन स्थान्यादेशभावः सम्पादितः। तदानीं यत् अपवादशास्त्रं वर्तते, अपवादात्मकं कार्यं वर्तते, तत्र उत्सर्गकृतमपि प्राप्नोति इति। तस्याः शङ्कायाः समाधानमपि भाष्ये प्रतिपादितं समाहितं वर्तते। अयम् उपोद्घातः। स्थानिवदादेशो नल्विधौ। आदेशः स्थानिवत् स्यात्। अलाश्रये विधौ स्थानिवद्भावः न प्रवर्तते इति। तत्र पक्षद्वयमस्ति। एकः प्रत्याख्यानपक्षः। कथं सूत्रं प्रत्याख्यातम् इत्युक्तौ पूर्वमुक्तम्। अनादेशे हलादौ विभक्तौ परतः युष्मदस्मदोः आत्वं विहितम्। युष्मदस्मदोरनादेशे, अनादेशे हलादौ विभक्तौ परतः आत्वं विधीयते। युवाभ्याम् आवाभ्याम् इति। तत्र अनादेशे इत्यस्य सार्धक्यं किं? युष्मभ्यं। यदि अनादेशे इति पदं न स्यात् तर्हि युष्मभ्यं। तत्र भ्यसोभ्यम् इति सूत्रेण भ्यस्प्रत्ययस्य भ्यमादेशः भ्यम् आदेशः कृतः। युष्मभ्यं हलादौ विभक्तौ परे विभक्तित्वं स्थानिवद्भावेन। तर्हि तत्र किं प्राप्नोति? आत्वं प्राप्नोति। युष्मदस्मदोः अनादेशे हलादौ विभक्तौ परतः इति। अनादेशे इति किमर्थमुक्तम्? आदेशात्मके विभक्तौ परतः आत्ववारणाय। यदि स्थानिवद्भावः न स्यात् तर्हि भ्यम् इत्यस्य विभक्तित्वं नास्ति, तर्हि अनादेशे इति व्यर्थं स्यात्। तद्व्यर्थं सत् किं ज्ञापयति? आदेशः स्थानिवत् स्यात् इति ज्ञापयति। अतः आदेशः स्थानिवत् इत्यस्य आवश्यकता नास्ति। अदो जग्धिः ल्यप्तिकिति इति ल्यप्ग्रहणात् अल्विधौ स्थानिवद्भावः न प्रवर्तते इति ज्ञाप्यते इत्यपि पूर्वमुक्तम्। अयं प्रत्याख्यानपक्षः। द्वितीयः पक्षः वर्तते आरम्भपक्षः। भवतु अतिदेशसूत्रम्। तर्हि अनल्विधौ इत्यत्र विधिपदघटितम् अनल्विधिग्रहणं किमर्थम् इति प्रश्नः। तस्य समाधानं किमुक्तं? प्राधान्येन अप्राधान्येन वा अलाश्रयणे स्थानिवद्भावनिषेधाय विधिग्रहणम् इति। एवं सर्वविभक्त्यन्तसमास सम्पादनाय विधिग्रहणम् इत्युक्तं पूर्वम्।
अत्र अनल्विधौ इति वर्तते, न अल्विधौ इति, न अल्विधिः। तत्र अला कस्य सम्बन्धः? स्थानिनः सम्बन्धः अथवा अविशेषेण स्थानिनोऽपि सम्बन्धः, आदेशस्यापि सम्बन्धः इति प्रश्नः भवति। यदि स्थान्यलाश्रये विधौ प्रतिषेधः अथवा अविशेषेण स्थान्यलाश्रये आदेशालाश्रये च प्रतिषेधः इति पक्षद्वयम्। तत्र पक्षद्वयं प्रस्तुतं वर्तते। अनयोः पक्षयोः कः विशेषः? पूर्वस्मिन् पाठ्यांशे तत्र उक्तम् अरुदिताम् रुदादिभ्यः सार्वधातुके इति। रुदादिभ्यः सार्वधातुके इत्यत्र वलादित्वं सार्वधातुकत्वं, वलादित्वं स्वतः वर्तते, तथापि अलाश्रयकार्यं भवति, अतः अनल्विधौ इति निषेधः प्रवर्तते इति शङ्कायाम् अयं विचारः प्रवर्तते। कः विचारः? आदेशिनि अलाश्रये स्थानिवद्भावः उत अविशेषेण इति। अनयोः पक्षयोः कः विशेषः? यदि पूर्वः पक्षः तत्र कः विशेषः, यदि द्वितीयः पक्षः तत्र कः विशेषः इति प्रश्नः जायते। एतावता पक्षद्वयं स्थानिवत्सूत्रस्य आरम्भपक्षे अनल्विधौ इत्यत्र पक्षद्वयम् आगतम्। आदेशिनि अलाश्रये, आदेशी नाम स्थानी, स्थान्यलाश्रये विधौ प्रतिषेधः उत अविशेषेण इति। इदानीं प्रथमः पक्षः स्वीक्रियते। आदेशिनि अलाश्रये विधौ प्रतिषेधः इति प्रथमः पक्षः। आदेश्यल्विधि प्रतिषेधे दोषः उच्यते कुरु वध पिबां गुणवृद्धि प्रतिषेधः इति। यदि स्थान्यलाश्रये विधौ प्रतिषेधः इत्युच्यते तर्हि त्रयः दोषाः उच्यन्ते। कुरु वध पिब, तत्र प्रतिषेधः गुणवृद्धि प्रतिषेधः। कुरु लघूपधगुणः प्राप्नोति, पिब तत्रापि लघूपधगुणः प्राप्नोति, वधकं तत्र वृद्धिः प्राप्नोति। कथं प्राप्नोति पश्यामः एकवारं। कुरु, कृञ् धातोः लोट् मध्यमपुरुषैकवचनं, सिप्रत्ययः हि आदेशः, अनन्तरं शपं बाधित्वा तनादिकृभ्य उहु उप्रत्ययः, ततः सार्वधातुकगुणः, अत उत्सार्वधातुके उत्वं कुरु हि एवं वर्तते। ततः उतश्च प्रत्ययादसंयोगपूर्वात् अनेन सूत्रेण हेः लुक् इदानीं कुरु एवं वर्तते। तत्र उप्रत्यय निरूपित अंगसंज्ञा कस्य? कुर् इत्यस्य। कृञ् धातोः अंगसंज्ञा वर्तते। कुतः? कृञ् धातोः उप्रत्ययः कृतः। तत्र कुर् इत्यस्य स्थानिवद्भावेन अंगसंज्ञा। यदि अंगसंज्ञा तदानीं
लघूपधगुणः प्राप्नोति। स्वाश्रयं लघूपधत्वम् आश्रित्य लघूपधगुणः प्राप्नोति। स्थान्यलाश्रय कार्यं न भवति, अतः अनल्विधौ इति निषेधः न प्रवर्तते। अयं दोषः एकः। एवं वधकं हनधातोः नुवल् प्रत्यये तत्र वधादेशे वधकम् अत्र स्थानिवद्भावेन किम् अतिदिश्यते? अंगसंज्ञा अतिदिश्यते। स्वाश्रय अदुपधत्वम् आश्रित्य अत उपधायाः उपधावृत्तिः प्राप्नोति वधकम् इत्यत्र। वध तस्य प्रतिषेधः वक्तव्यः। पिब पाधातोः लोटि मध्यमपुरुषैकवचने शप्रत्यये सिप्रत्यये हि आदेशे ततः शप्रत्यये पघ्रात्मा इति सूत्रेण पिबादेशे पिब हि अतो हेः लुक् कृतः। अत्रापि पिब पिब इत्यस्य स्थानिवद्भावेन अंगसंज्ञा। स्वाश्रय लघूपधत्वं तदाश्रित्य अत्र लघूपधगुणः प्राप्नोति। एवं रीत्या स्थान्यलाश्रये विधौ त्रयः दोषाः प्रसज्यन्ते। अयं प्रथमपक्षे। इत्थं प्रथमपक्षे त्रयः दोषाः प्रदर्शिताः। भवतु द्वितीयः पक्षः आदेश्यादेशः। आदेश्यादेशः स्थान्यलाश्रये स्थानिवद्भावनिषेधः। आदेशालाश्रयेऽपि स्थानिवद्भावनिषेधः। तदानीं सुप्तिङ्कृद् अतिदिष्टेषु अतिदिष्टेषु नाम अतिदिष्टः आदेशः। सुप्तिङ्कृतां ये आदेशाः वर्तन्ते तत्र उपसंख्यानं प्रतिषेधः प्राप्नोति। तेषां कार्याणां तत्र संपादनाय प्रतिषेधः वारणीयः। स्थानिवद्भाव प्रतिषेधः वारणीयः। एकम् उदाहरणं पश्यामः। सुप्तिङ्कृत् इति किल तेषाम् आदेशाः। वृक्षाय रामाय वृक्षशब्दात् चतुर्थी एकवचने ङे प्रत्यये ङेर्यः इति सूत्रेण यादेशे सुपि च ययादौ सुपि परे अदन्तस्य अंगस्य दीर्घः भवति। इदानीम् आदेश अलाश्रय कार्यं भवति सुपि च इति दीर्घः। कुतः? ययादित्वम् आश्रित्य सुपि च इति दीर्घः। अतः आदेशालाश्रय कार्यं भवति। तदानीं स्थानिवद्भावनिषेधः। यदि स्थानिवद्भावनिषेधः तदानीं सुप्त्वस्य अतिदेशः न भवति। यदि सुप्त्वं नातिदिश्येत तर्हि सुपि च इति दीर्घः न भवेत्। अयमेकः दोषः। तिङ् अरुदिताम् अरुदिताम् ऋद् धातुः लङ् तस्प्रत्ययः तस्थस्थमिपान्तान्तं तामः ताम् आदेशः। अत्र किं भवति? रुदादिभ्यः सार्वधातुके अनेन सूत्रेण इडागमः कर्तव्यः। तत्र किं किं वर्तते? वलादेः सार्वधातुकस्य इडागमः इति। वलादित्वं
सार्वधातुकत्वं च अपेक्ष्यते। वलादित्वम् अपेक्ष्य इदं कार्यं प्रवर्तते इत्युक्तौ आदेश अलाश्रय कार्यं भवति। तदानीं स्थानिवद्भाव निषेधः, अर्थात् अत्र सार्वधातुकत्वम् अतिदेष्टुं न शक्यते। तर्हि हृदादिभ्यः सार्वधातुके अनेन सूत्रेण इडागमः न भवेत् अरुदिताम्। एवञ्च अत्रापि प्रतिषेधः स्थानिवद्भाव प्रतिषेधः प्राप्नोति। एवं कृदतिदिष्टं नाम कृत्प्रत्ययस्य कृदतिदिष्टेषु भुवनं सुवनं भूधातोः औणादिकः क्युप्रत्ययः, परन्तु प्रत्ययत्वम् अपेक्ष्यते। क्यु इति प्रत्ययः भवति, युवोरणाकौ अना इति प्रत्ययः न भवति। अचिष्णुधातु भ्रवां युवोर्यङ् वङ्गौ अजादौ प्रत्यये अजादित्वं स्वतः वर्तते, आदेश संबंधी भवति। अतः आदेश अलाश्रय कार्यं भवति। तस्मिन् कर्तव्ये स्थानिवद्भाव निषेधात् प्रत्ययत्वस्य अतिदेशः नास्ति। तदानीम् अत्र उभङ्गादेशः न भवेत् इति। एवं रीत्या प्रथमपक्षेपि दोषः वर्तते, द्वितीयपक्षेपि दोषः वर्तते। एवं रीत्या पक्षद्वयेपि दोषः प्रदर्शितः। इदानीं पृच्छते, अनयोः पक्षयोः कः पक्षः ज्यायान् इति। तदानीम् उच्यते, आदेशिनि अलि आश्रीयमाणे प्रतिषेधः नाम स्थान्यलाश्रये कार्ये कर्तव्ये अनल्विधौ इति प्रतिषेधः इति प्रथमपक्षः ज्यायान् इति। तर्हि तस्मिन् पक्षे दोषाः वर्तन्ते किल, ततः पूर्वं किञ्चित् वक्तव्यम्। अरुदिताम् इति वर्तते किल, तत्र अरुदिताम् इत्यत्र किं न प्राप्नोति, वलादित्वम् आश्रित्य हृदादिभ्यः सार्वधातुके इति सूत्रेण इडागमः कर्तव्यः। अतः वलादित्वम् आश्रित्य प्रवर्तमानं कार्यम् अलाश्रयात्मकं भवति, अल्विधौ इति निषेधः प्रवर्तते। अतः अरुदिताम् इत्यत्र इड अनापत्तिः दोषः इति। तत्र समाधानमुच्यते, हृदादिभ्यः सार्वधातुके इत्यत्र द्वयम् अपेक्ष्यते। एकं वलादित्वम्, अपरं सार्वधातुकत्वं। वलादौ सार्वधातुके परे इति। तत्र अतिदेशः यस्य निमित्तस्य अभावात्, यस्य धर्मस्य अभावात् यत् कार्यं न प्रवर्तते, तस्य कार्यस्यैव तत्र अतिदेशः अपेक्ष्यते, न तु अन्यस्य। प्रकृते वलादित्वं स्वतः वर्तते, कस्य अपेक्षा वर्तते, सार्वधातुकत्वस्य। अतः सार्वधातुकत्वम् अतिदेष्टुं शक्यते, तदानीम् अल्विधित्वं नास्ति, अनल्विधौ इति निषेधः न प्रवर्तते इति। एवञ्च स्थान्यलाश्रये विधौ प्रतिषेधः इति
प्रथमपक्षः भवतु इति इत्युक्तौ तदानीं स्मार्यते अस्तु तर्हि आदेशिनि अलि आश्रीयमाणे प्रतिषेधः इति भवतु प्रथमपक्ष एव भवतु स्थान्यलाश्रये विधौ प्रतिषेधः इति तदानीं प्रथमपक्षे त्रयः दोषाः उक्ताः कुरु वध पिबां गुणवृद्धिप्रतिषेधः इत्युक्तौ नैष दोषः एते परिह्रियन्ते कथम् एतेषां परिहारः प्रथमः दोषः कुरु इत्यत्र स्थानिवद्भावेन अंगसंज्ञाम् आश्रित्य स्वाश्रयं लघूपधत्वञ्च आश्रित्य लघूपधगुणः प्राप्नोति इति परन्तु अयं परिह्रियते कथं परिह्रियते अत उत्सार्वधातुके अनेन सूत्रेण उत्वं कृतम् अत उत्सार्वधातुके इति सूत्रेण उत् इति तपरकरणं कृतं तपरकरण सामर्थ्यात् तस्य परिवर्तनं न भवति नाम तस्य आदेशः कोऽपि न भवति एवञ्च तपरकरण सामर्थ्यात् कुरु इत्यत्र लघूपधस्य उकारस्य गुणः न भवति इति अयं प्रथमः दोषः परिहृतः द्वितीयः दोषः पिब इत्यत्र पिब इति पिब जघ्रधमतिष्ठ इति किल पाघ्राध्मा इति सूत्रेण पिबादेशः विधीयते अयम् अदन्तः आदेशः अकारान्तः आदेशः पिब इति तर्हि लघूपधत्वं नास्ति अतः लघूपधत्वाभावेन तत्रापि पुगन्तलघूपधस्य च इति दोष इति लघूपधगुणः न प्रवर्तते तृतीयः दोषः उक्तः वधकं नुवुल् प्रत्ययः इत्यभिप्रायेण अत उपधायाः इति सूत्रेण वृद्धिः प्राप्नोति इति तत्र परिहारः उच्यते अत्र नुवुल् प्रत्ययः न किन्तु औणादिकः क्युन् प्रत्ययः क्युप् प्रत्ययः अयं कित् भवति यदि कित् भवति तर्हि किङिति च कितिङिति प्रत्यये परे गुणः न भवति एवमेव वृद्धिरपि न भवति एवञ्च वधकम् इत्यत्रापि दोषः नास्ति एवं रीत्या प्रथमपक्षे ये दोषाः उक्ताः ते सर्वेपि दोषाः परिहृताः अतः प्रथमपक्षः श्रेष्ठः इति सिद्धान्तितः अयमन्यः अंशः एकदेशविकृतस्य उपसंख्यानम् इति यत्र एकदेशस्य विकारः भवति तत्रापि स्थानिवद्भावः वक्तव्यः एकम् उदाहरणं सुप्तिङन्तं पदं सुबन्तं तिङन्तं च पदसंज्ञं भवति पचति पचति इत्यस्य तिङन्तत्वेन पदसंज्ञा सिद्ध्यति परन्तु लोट् मध्यमपुरुषैकवचने पचतु पचतु पचतात् इति किल पचतु इदानीं तु इति तिङ् न भवति येरुः लोटः इकारस्य उकारः विधीयते तत्र एकदेशस्य विकारः आगतः विकारः जातः तर्हि पचति इत्यस्य यथा पदसंज्ञा सिद्ध्यति तद्वत् पचतु इत्यस्य तिङन्तत्वाभावेन सुप्तिङन्तं पदम् इति सूत्रेण पदसंज्ञा न सिद्ध्येत्
तदर्थम् एकदेशविकृतस्य उपसंख्यानम् इति। यत्र एकदेशस्य विकारः भवति तत्र स्थानिवद्भावः वक्तव्यः। एवञ्च पचतु स्थानिवद्भावेन तिङ्त्वम् अतिदिश्यते, तदानीं तिङन्तत्वेन पचतु इत्यस्य पदत्वं सिद्ध्यति। एवं सति कश्चन आक्षिपति एकदेशविकृतस्य अनन्यत्वात् सिद्धम् इति। एकदेशविकृतम् अनन्यवत् इति परिभाषा वर्तते। लोकन्यायसिद्ध इयं परिभाषा छिन्नपुच्छे शुनि यथा श्वत्वव्यवहारः एवमेव यत्र एकदेशस्य विकारः भवति तत्र सः अन्यवत् न भवति, तत् अन्यवत् न भवति, अनन्यवत्। एवञ्च पचति पचतु एकदेशस्य विकारः जातः, एकदेशविकारेपि अन्यवत् न भवति। अतएव एकदेशविकृतन्यायेनैव पदत्वं सिद्ध्यति, तिङन्तत्वं सिद्ध्यति। ततः पदत्वसिद्धौ एकदेशविकृतस्य स्थानिवद्भावः वक्तव्यः इति वचनस्य आवश्यकता नास्ति इति आक्षेपः कृतः केनचित्। एतावता किमुक्तम्? एकदेशविकृतस्य उपसंख्यानम् इत्युक्ते कश्चन प्रकारान्तरेण एकदेशविकृतस्य स्थानिवद्भावं साधयति। कथं साधयति? एकदेशविकृतम् अनन्यवत् इति परिभाषया पदत्वं साधयति। तदानीं कश्चन एकदेशी शङ्कते अनित्यविज्ञानन्तु तस्मादुपसंख्यानम् इति। यदि एकदेशविकृतम् अनन्यवत् एकदेशस्य विकारः येरुः इकारस्य स्थाने उकारः नाम इकारस्य निवृत्तिः उकारस्य उत्पत्तिः, तदानीं शब्द अनित्यत्व प्रसंगः। शब्द नित्यतावादिनः वैयाकरणाः अनादिनिधनं ब्रह्म शब्दतत्वं यदक्षरं विवर्ततेऽर्थभावेन प्रक्रिया जगतो यतः। एवं रीत्या शब्दनित्यतावादिनः वैयाकरणाः इदानीं यदि एकदेशस्य विकारः भवति तदानीं शब्दानाम् अनित्यत्वम् आपतति। अतः एकदेशविकृतमनन्यवत् इति परिभाषया सम्पादयितुं नैव शक्यते। तस्मादुपसंख्यानम् एकदेशविकृतस्य स्थानिवद्भावः वक्तव्यः इति। अयमेव अंशः प्रकारान्तरेण भारद्वाजीयाः पठन्ति। तैरपि तदेव उक्तम्। अनित्यविज्ञानन्तु तस्मादुपसंख्यानम् अनादेशत्वात् रूपान्यत्वाच्च इति। नाम अनित्यत्वं शब्दानाम् आगच्छति, अतः एकदेशविकृतस्य स्थानिवद्भावः वक्तव्यः इति भारद्वाजीयाः पठन्ति। परन्तु पूर्वत्र अत्र फले भेदः नास्ति। कुत्र भेदः वर्तते? एतैः हेतुद्वयं प्रदर्शितम्। अनादेशत्वात् रूपान्यत्वाच्च इति। अनादेशत्वात् रूपान्यत्वात्, रूपान्यत्वात् ति इति रूपम् अन्यत्, तु
इति रूपम् अन्यत्। अतः स्वरूपभेदेन तु ति न भवति। अनादेशत्वात् येरुः इति सूत्रेण येः उः इकारस्य उकारः आदेशः, ति इत्यस्य तु इति आदेशः न। अतः अनादेशत्वात् रूपाण्यत्वाच्च अत्र किं वक्तव्यं? यत्र एकदेशस्य विकारः भवति तत्र स्थानिवद्भावः न प्राप्नोति, तदर्थम् एकदेशविकृतस्य स्थानिवद्भावः वक्तव्यः इति अपूर्वं वचनं कर्तव्यम् इति शङ्का वर्तते। समाधानम् उच्यते इमेपि आदेशाः, इमेपि नाम ति तु अनयोरपि आदेशत्वं वर्तते। आदिश्यते यः सः आदेशः इति। अर्थात् समाधातुः अयम् आशयः। येरुः इति सूत्रं वर्तते, तत्र येः इति षष्ठ्यन्तं पदं वर्तते। अतः इकारः स्थाने भवति, उः उकारः आदेशः वर्तते, ति तु अनयोः स्थान्यादेशभावः नास्ति इत्युक्तौ समाधातुः आशयः कः? आनुमानिकः स्थान्यादेशभावः ग्राह्यः इति। बुद्धिविपरिणामेन आनुमानिकः स्थान्यादेशभावः। ति बुद्धौ तु बुद्धिः कार्या, पचति बुद्धौ पचतु बुद्धिः कार्या, इकार बुद्धौ उकार बुद्धिः कार्या इति। एवञ्च अयमपि आदेशः भवति, अर्थात् आनुमानिकः आदेशः भवति इति। एवं समाधानम् उक्तं सिद्धान्तिना। एवं समाहिते कश्चन तटस्थः सिद्धान्तिनः अभिप्रायम् अविज्ञाय शङ्कां करोति। आदेशः स्थानिवदिति चेत् न, अनाश्रितत्वात् आदेशः स्थानिवत् इति वक्तुं न शक्यते। नाम ति इत्यस्य तु इति आदेशः इति वक्तुं न शक्यते। कुतः? अनाश्रितत्वात् इति हेतुः। यः अत्र आदेशः नासौ आश्रीयते। येरुः इति सूत्रे आदेशः उकारः, परन्तु पदसंज्ञायां सः न आश्रीयते। यश्च आश्रीयते तु नासौ आदेशः, असौ आदेशः न भवति। अतः आदेशः स्थानिवत् इति वक्तुं न शक्यते। उक्तावपि प्रकृते पचतु इत्यस्य सुप्तिङन्तं पदमिति पदसंज्ञा न सिद्ध्यति इति तटस्थस्य कस्यचित् आक्षेपः। कथं शङ्का कृता? यः आदेशः नासौ आश्रीयते, यः आश्रीयते सः तत्र नास्ति इति। कः आश्रीयते? समुदायः। पचतु तु इति समुदायः। परन्तु तत्र कः वर्तते? येरुः उ इति अवयवः वर्तते। अतः आदेशः स्थानिवत् न, पचतु इत्यस्य पदसंज्ञा
न सिद्ध्यति इति केनचित् शंका कृता तटस्थेन। इदानीम् एकदेशी कश्चन समादधाति अभ्यन्तरो हि समुदायस्य अवयवः। समुदायस्य अवयवः अभ्यन्तरः। समुदायः अवयवातिरिक्तः समुदायः पार्थक्येन नास्ति। अवयवानां मेलनमेव समुदायः। अतः अभ्यन्तरः समुदायस्य अवयवः। तस्य दृष्टान्तः दीयते। वृक्षः प्रचलन् सः अवयवैः प्रचलति। वृक्षः इत्युक्तौ अवयवी। तस्य अवयवाः शाखाः। यदि वृक्षस्य प्रचलनं भवति तर्हि शाखानामपि प्रचलनं भवति। कुतः? अभ्यन्तरः समुदायस्य अवयवः। एवञ्च प्रकृते तु इति समुदायः आश्रीयते। समुदायस्य निमित्तत्वेपि तत्र अवयवस्यापि निमित्तत्वम् इति। एवञ्च पचतु येरुः तत्र इकारस्य आश्रयणेपि इकारस्य उकारादेशेपि तत्र पचति पचतु ति तु इति अनयोः तत्र समुदायस्य आश्रयणेपि समुदाय अंतर्गतः अभ्यन्तरः अवयवः भवति इति समुदायनिमित्तकं यद्वर्तते तत् अवयवस्यापि भवति। अवयवनिमित्तकं यद्वर्तते तत् समुदायस्य न। समुदायनिमित्तकं यद्वर्तते तत् समुदायस्यापि अवश्यं प्रवर्तते। एवञ्च समुदायस्य अवयवः अभ्यन्तरः भवति इति तत्र स्थानिवद्भावः सिद्ध्यत्येव इति एकदेशिना समाहितम्। इदानीं यदि तत्र एकदेशिना यदुक्तं तत्र विषये आक्षेपः क्रियते। आश्रय इति चेत् अल्विधि प्रसंगः इति। यदि समुदायनिमित्तकं तर्हि तत्र अवयवनिमित्तकमपि तद्भवति इति। समुदाय अभ्यन्तरः अवयवः इति। तर्हि समुदायस्य यत् कार्यं प्राप्नोति तत्कार्यम् अवयवाश्रितं भवति इति अल्विधित्वेन अनल्विधौ इति निषेधः प्रवर्तते किल। सैव शंका कृता। आश्रय इति चेत् अल्विधि प्रसंगः। यदि अभ्यन्तरः समुदायस्य अवयवः इति दृष्टान्तेन इति न्यायेन यदि साध्यते तर्हि अल्विधित्वेन नाम अवयवः अवयवनिमित्तकं तत्र अपेक्ष्यते प्रवर्तते। अतः अवयवनिमित्तकत्वेन अल्विधित्वात् अनल्विधौ इति निषेधः प्रवर्तते किल इति आक्षेपः कृतः। तदानीं सिद्धान्तिना समाधानमुक्तं नैष दोषः। कथं समाधानमुक्तम्? अथवा उक्तम् आदेशग्रहणस्य प्रयोजनम् आदेशमात्रं स्थानिवत् यथा स्यात् इति। आदेशस्य प्रयोजनं किम्? आदेशमात्रं स्थानिवत् यथा स्यात्। अर्थात् को वार्थः? श्रौतस्थान्यादेशभावस्य ग्रहणम् एवमेव आनुमानिकस्थान्यादेशभावस्यापि ग्रहणम्। एवञ्च नास्ति दोषः। ति इत्यस्य
ति इति बुद्धौ तु इति बुद्धिः कार्या इति बुद्धिविपरिणामः अतः पचति पचतु बुद्धिविपरिणामेन स्थान्यादेशभावस्य सिद्धत्वात् सुप्तिङन्तं पदम् इति पदसंज्ञा सिद्ध्यति इति सिद्धान्तिना समाहितम्। ततः शंका क्रियते अनुपपन्नं स्थान्यादेशत्वं नित्यशब्दत्वात् शब्दानां नित्यत्वम् अतः स्थानी आदेशः इति कथं संगच्छते। स्थानी यः भूत्वा न भवति सः स्थानी, यः अभूत्वा भवति सः आदेशः। अतः उत्पत्तिः नाशः तर्हि शब्दनित्यतायाः भङ्गः भवति इति शंका। शंकायां समाधीयते सिद्धन्तु यथा लौकिकवैदिकेषु लौकिकदृष्टान्तेन वैदिकदृष्टान्तेन प्रदर्श्यते अभूतपूर्वेपि स्थानशब्दः वर्तते इति। गुरोः स्थाने एवं सोमस्य स्थाने पूतिका तृणानि, गुरोः स्थाने शिष्यः, उभयत्रापि अभूतपूर्वत्वं वर्तते। तत्रापि स्थानशब्दस्य प्रसंगे इत्यर्थः। एवञ्च अभूतपूर्वेपि स्थानशब्दस्य प्रयोगः वर्तते इति शंका वारिता। ततः अंशः प्रकारान्तरेण समाहितं भवतु भूतपूर्वे चापि स्थानशब्दः भवतु। तत्र बुद्धिविपरिणामः स्वीकृतः। बुद्धिविपरिणामात् बुद्धिविपरिणामः नाम आनुमानिकस्थान्यादेशभावः। एवञ्च तिबुद्धौ तु बुद्धिः तत्र उत्पत्तिः नाशः इत्यर्थः तत्र नास्ति। एवञ्च भूतपूर्वेपि स्थानशब्दः भवतु नाम तथापि दोषः नास्ति इति। अन्यः अंशः बुद्धिविपरिणामः नाम आनुमानिकस्थान्यादेशभावः स्वीकृतः। यदि बुद्धिविपरिणामः स्वीक्रियेत तर्हि दोषः उच्यते। अपवादे उत्सर्गकृतं प्राप्नोति कर्मण्यन् अण् तस्य अपवादः आतोनुपसर्गे कः इति। अन् प्रत्ययं बाधित्वा कप्रत्ययः भवति इति। तर्हि बुद्धिविपरिणामः किल अन् प्रसंगे कबुद्धिः कार्या। तर्हि कप्रत्यये अपवादे उत्सर्गकृतं नित्वप्रयुक्तं कार्यं तत्र वृद्ध्यादिकं प्राप्नोति। अयं दोषः। तस्य परिहारः उच्यते। उक्तं वा पूर्वमेव अस्य परिहारः उक्तः। कथं तत्र उक्तं? विषयेण नानालिङ्गकरणात् सिद्धं नाम कर्मण्यन् आतोनुपसर्गे कः इति नानालिङ्गकरणं कृतं। कित्वं नित्वम् इति नानालिङ्गकरणात् कित्वप्रयुक्तकार्यम् एवं नित्वप्रयुक्तकार्यम् अनयोः साङ्कर्यं तत्र नैव वर्तते इति। एवं समाधानान्तरमुच्यते सिद्धन्तु षष्ठी निर्दिष्टस्य स्थानिवद्वचनात् दिवादिभ्यः स्यन् दिवादिभ्यः स्यन् कर्तरि शप् तुदादिभ्यः शः इति षित्करणं कृतं। पृथक् पृथक् तेन किं ज्ञाप्यते? यत्र षष्ठी निर्दिष्टं भवति तत्रैव स्थानिवद्भावः इति। षष्ठी निर्दिष्टस्य स्थानिवद्वचनम्। एवञ्च बुद्धिविपरिणामस्थले अपवादे उत्सर्गकृतस्य प्राप्तिः नास्ति इति एवं रीत्या दोषः परिहृतः।